इति श्रीमद्भागवत महापुराणं तृतीयस्कन्धः एकादशोऽध्यायः। मैत्रेय उवाच चरमः सद्विशेषाणाम् अनेको संयुतः सदा परमाणुः स विज्ञेयो नृणामैक्यभ्रमो यतः तत एव पदार्थस्य स्वरूपावस्थितस्य यत् कैवल्यं परममहान् अविशेषो निरन्तरः। एवं कालोऽप्यनुमितः सौक्ष्म्ये स्थौल्ये च सतम संस्थानभुक्त्या भगवान् अव्यक्तो व्यक्तभुग्विभुः स कालः परमाणुर्वै यो भुङ्क्ते परमाणुतां सतो विशेषभुग्यस्तु स कालः परमो महान्। अणोर्ध्वौ परमाणु स्यात् रसरेणुस्त्रयः स्मृतः जालार्घरश्यावगतः अमेवानुपतन्नगात्। त्रसरेणुत्रिकं भुङ्क्ते यः कालः स धृति स्मृतः शतभागस्तु वेदः स्यात् तैस्त्रिभिस्तु लवः स्मृतः निमेषः त्रिलवो ज्ञेय आम्नातस्ते त्रयः क्षणः क्षणान् पञ्चविदुः काष्ठां लघुता दश पञ्च च लघूनि वै समाम्नाता दश पञ्च च नाडिका ते द्वे मुहूर्तः प्रहरः षड्यामसप्तवानृणां द्वादशार्धफलोन्मानं चतुर्भिश्चतुरङ्गुलैः स्वर्णमाशैः कृतच्छिद्रं यावत् प्रस्थजलप्लुतं यामाश्चत्वारश्चत्वारो मर्त्याणामहनीवुभे पक्षः पञ्चदशाहानि शुक्लः कृष्णश्च मानद तयोः समुचयो मासः पितॄणां ददाहर्निशं द्वौ तावृतुः षडयनं दक्षिणं चोत्तरं दिवि अयने चाहनि प्राहुः वत्सरो द्वादश स्मृतः संवत्सरशतं नृणां परमायुर्निरूपितं ग्रहर्क्षताराचक्रस्तः परमान्वादिना जगत् संवत्सरावसानेन पर्येत्यानिमिषो विभुः संवत्सरः परिवत्सर ईढावत्सर एव च अनुवत्सरो वत्सरश्च विदुरैवं प्रभाष्यते यस्तृज्य शक्तिमुरुतो उच्छ्वसयन् स्वशक्त्यां पुंसो भ्रमाय दिवि धावति भूतभेदः कालाज्ञया गुणमयं क्रतुभिर्वितन्वन् तस्मै बलिं हरत वत्सर पञ्चकाय। विदुर उवाच पितृदेव मनुष्याणाम् आयुः परम् इदं स्मृतं परेषां गतिमाचक्ष्व ये स्युः कल्पाद् बहिर्विदः भगवान् वेदकालस्य गतिं भगवतो ननु विश्वं विचक्षते धीरा योगराध्येन चक्षुषा। मैत्रेय उवाच कृतं त्रेता द्वापरं च कलिश्चेति चतुर्युगं दिव्यैर्द्वादशभिर्वर्षैः सावधानं निरूपितं चत्वारि त्रीणि द्वे चैकं कृतादिषु यथाक्रमं संख्यातानि सहस्राणि द्विगुणानि शतानि च सन्ध्यांशयोरन्तरेण यः कालः शतसंख्ययोः तमेवाहुर्युगं तज्ञा यत्र धर्मो विधीयते धर्मश्चतुष्पान्मनुजान् कृते समनुवर्तते स एवानयेष्वधर्मेण व्येति पादेन वर्धता त्रिलोक्यायुगसाहस्रं बहिरा ब्रह्मणो दिनं तावत्येव निशातात यन्निमीलति विश्वसृक्।
निशावसानारब्धो लोककल्पोऽनुवर्तते यावद्दिनं भगवतो मनुन्पुञ्जंश्चतुर्दश स्वं स्वं कालं मनुर्भुङ्क्ते साधिकां हि एकसप्ततिं मन्वन्तरेषु मनवः तद्वंश्या ऋषयः सुराः भवन्ति चैव युगपत् सुरेशाश्चानुये च तान् येष दैनन्दिनः सर्गो ब्राह्मस्त्रैलोक्यवर्तनः तिर्यं नृपितृदेवानां सम्भवो यत्र कर्मभिः मन्वन्तरेषु भगवान् बिभ्रत्सत्वं स्वमूर्तिभिः मन्वादिभिर्यिदं विश्वम् अवध्युदितपौरुषः तमो मात्राम् उपादाय प्रतिसंरुद्धविक्रमः कालेनानुगताशेष आस्ते तूष्णीं धिनात्यये तमेवान्वपिधीयन्ते लोका भूरादयस्त्रयः निशायामनुवृत्तायां निर्मुक्त शशिभास्करं त्रिलोक्यां दह्यमानायां शक्त्या सङ्कर्षणाग्निना यान्त्यूष्मणा महर्लोकात् जनं मृग्वादयोर्धिताः तावत् त्रिभुवनं सद्यः कल्पान्तैधित सिन्धवः प्लावयन्त्युत्कटाटोप चण्डवातेर्यितोर्मयः अन्तः स तस्मिन् सलिल आस्ते अनन्तासनो हरिः योगनिद्रानिमीलाक्षः स्तूयमानो जनालयैः एवं विदैरहोरात्रैः कालगध्योपलक्षितैः अपक्षितमिवास्यापि परमायुर्वयशतं यदर्थम् आयुषस्तस्य परार्धमभिधीयते पूर्वः पराधोऽपक्रान्तो यपरोध्य प्रवर्तते पूर्वस्यादौ परार्धस्य ब्राह्मो नाम महानभूत् अल्पो यत्राभवद्ब्रह्मा शब्दब्रह्मीति यं विदुः तस्यैव चान्ते कल्पोऽभूद् यं पाद्ममभिचक्षते यद्धरेर्नाभिसरस आसीत् लोकसरोरुहम् अयं तु कथितः कल्पो द्वितीयस्यापि भारत वाराह इति विख्यातो यत्रासीत् सूकरो हरिः कालोऽयं द्विपरार्धाख्यो निमेष उपचर्यते अव्याकृतस्यानन्तस्य अनाद्यैर्जगदात्मनः कालोऽयं परमान्वादिः द्विपरार्धान्त ईश्वरः नैवेशितुं प्रभुर्भुम्न ईश्वरो धाममानिनां विकारैः सहितो युक्तैः विशेषादिभिरावृतः आण्डकोशो बहिरयं 50 कोटिविस्तृतः दशोत्तरादिकैर्यत्र प्रविष्टः परमाणुवत् लक्ष्यते अन्तर्गताश्चान्ये कोटिशो हि अण्डराशयः तदाहुरक्षरं ब्रह्म कारणकारणं विष्णोर्धाम परं साक्षात् पुरुषस्य महात्मनः। ओम इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे 11 गोविन्द नाम संकीर्तनं गोविन्द गोविन्द।